्यै नमः ॐ विकृत्यै नमः ॐ विद्याय नमः ॐ सर्वभूतप्रदायै नमः ॐ श्रद्धायै नमः ॐ विभूत्यै नमः ॐ सुरभ्यै नमः ॐ परमात्मिकायै नमः ॐ वाचे नमः पद्मलयाये नमः ॐ पद्माये नमः ॐ शुचायै नमः ॐ स्वाहाये नमः ॐ साध्वाय नमः ॐ सुधाये नमः ॐ धन्याये नमः ॐ हिरण्याय नमः ॐ लक्ष्मे नमः नित्यपुष्टाय नमः नि ॐ विभवर्ये नमः ॐ आदित्ये नमः ॐ दीत्ये नमः ॐ दीप्ताये नमः ॐ वसुधाये नमः ॐ वसुधारिण्यै नमः ॐ कमलाये नमः ॐ कान्ताय नमः ॐ कामाक्षै नमः ॐ क्रोधसम्भवायै नमः ॐ अनुग्रहप्रदायै नमः ॐ बुद्धाय नमः ॐ अनगायै नमः ॐ हरिवल्लभाय नमः ॐ अशोकाय नमः ॐ अमृताय नमः ॐ दीप्ताय नमः ॐ लोकशोकविनाशिन्ये नमः ॐ धर्मनिलयाय नमः ॐ करुणायै नमः ॐ लोकमात्रे नमः ॐ पद्मप्रियायै नमः ॐ पद्महस्ताय नमः ॐ पद्माक्षे नमः ॐ पद्मसुन्दर्ये नमः ॐ पद्मोभवाये नमः ॐ पद्ममुखायै नमः ॐ पद्मनाभप्रियाये नमः ॐ रमाये नमः ॐ पद्मलाधारायै नमः ॐ देव्ये नमः ॐ पद्मिन्यै नमः ॐ पद्मगन्धिन्यै नमः ॐ पुण्यगन्धाये नमः ॐ सुप्रसन्नाये नमः ॐ प्रसादाभिमुखाय नमः ॐ प्रभाये नमः ॐ चन्द्रवदनायै नमः ॐ चन्द्रायै नमः ॐ चन्द्रसहोदर्ये नमः ॐ चतुर्भुजायै नमः ॐ चन्द्ररूपाय नमः ॐ इन्दिराय नमः ॐ इन्दुशीतलायै नमः ॐ महल्यादजनिन्यै नमः ॐ पुष्ट्यै नमः ॐ शिवायै नमः ॐ शिवकर्ये नमः ॐ सत्यै uh. नमः ॐ विमलायै नमः ॐ विश्वजनिन्यै नमः ॐ तुष्ट्यै नमः ॐ दरिद्रनाशिन्यै नमः ॐ प्रीतिपुष्करिण्यै नमः ॐ शान्ताय नमः ॐ शुक्लम्भराय नमः ॐ श्रिये नमः ॐ भास्कराय नमः ॐ बिल्वनिलयाय नमः ॐ वरोराय नमः ॐ यशस्विन्ये नमः ॐ वसुन्धराय नमः ॐ उदराङ्गाय नमः ॐ हरिन्े नमः ॐ हेममालिन्ये नमः ॐ धनदानिकार्यै नमः ॐ सिद्धायै नमः ॐ स्वर्णसौम्यायै नमः ॐ शुभप्रधाय नमः ॐ नृपमेष्मगतनन्दनायै नमः ॐ वरलक्ष्मै नमः ॐ वसुप्रधाय नमः ॐ शुभायै नमः ॐ हिरण्यप्रकारायै नमः ॐ समुद्रतनयायै नमः ॐ जयाय नमः ॐ मङ्गलदेव्ये नमः ॐ विष्णुवक्षस्थलवासिन्ये नमः ॐ विष्णुपत्ने नमः ॐ प्रसन्नाक्षे नमः ॐ नारायण नारायणसर्वश्रिताय नमः ॐ दरिद्रध्वंसिन्यै नमः ॐ देव्ये नमः ॐ स्वर्णप्रदवारिण्ये नमः ॐ नवदुर्गे नमः ॐ महाकाल्ये नमः ॐ ब्रह्मविष्णुशिवात्मिकायै नमः ॐ त्रिलोकज्ञानसम्पन्नायै नमः ॐ भुवनेश्वरि नमः